यस्ते मन्यापि सत्त्वस्य सायकसः ओजः पुष्यति विश्वमानिषक् साह्यापदा समार्यन्तया युना सहस्रतेन सहसा सहस्रता मन्युरिन्द्रा मन्युरेपासदेवो मन्युर्होता वरुणो जातवेदाः मन्युं विष ईळते मानुषीर्या पाहिना मन्या तपसा सतोषाः अभीः मन्या तपसस्तवीयां तपसा युजा विधिः शत्रून् अमित्रः वृत्रः दस्युहा च विश्वापसून्यापरात्तन्नः त्वं हि मन्या अभिभूत्योजास्त्वयम्भोर्भामा अभिमादिशाः विश्वदर्शनिः सहुरिः सह वानस्मास्वोजः पृतनासु देहि अभागस्तन्नपरेतो अस्मितभक्रत्वादभिषश्च प्रदेतः तन्त्वा मन्नाक्रतुज्जहीलाहं स्वातनूर्बलदेयायमेहि अयन्ते अस्त्युपमेह्यर्वान् प्रतीतीतस्तहुरे विस्तरायः मन्या वज्रन्नभिमामाववृत्स्वहनावदस्यू हृदपाध्यापे अभिप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्घना बभूति सुहोऽपि ते धरुणं मध्वो अग्रमभावभांशप्रथमापि पापा तया मन्ना सरथमारुजन्तो हर्षमाणासोऽधुषता परित्ता तिग्मेषव आयुधा संशिशान अभिप्रयन्तु नराग्निरूपाः अग्निरिव मन्नात्युषितस्तहस्रसेनानीन्नस्तहुरे हूत एधि हत्वा ये शत्रूनु विभजस्य वेद ओजो विमानो विमृतोऽनुदस्त सहस्रमन्या अभिमादिमस्त्रे रुजन् मृणन् प्रमृणन् प्रेहि शत्रून् उग्रन्ते पाजानन्वारुरुद्रे वशीवसं नयस एकजत्वम् एको बहूनामशिमन्यवीलिता विषं विषं युधजे संशिशाति अकृत्तऋत्वया युजा भजं जुमन्तं घोषं विरजाय कृण्महे विदेशकृन्द्रैवानवभ्रवो ओस्माकं मल्ला अधिपाभवेखा प्रियन्ते नाम सहुरे गृणीमसि विद्वासमुत्संयता बभूथ आभूत्या सहजावत्यसायकसः बिभस्य बभूत उत्तरम् कृत्वा नामल्ला सह मेत्येधिमहाधनस्य पुरुहूत संसृजी संसृष्टं धनमुभयं समाकृतमस्मभ्यम् दत्तां वरुणश्च मन्युः भियं दधानाहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम्।